श्रीबुधकौशिकमुनिविरचितं श्रीरामरक्षास्तोत्रम् ॐ श्रीगणेशाय नमः ॐ अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमान् हनुमान् कीलकं श्रीरामचन्द्रप्रीत्यध्ये रामरक्षास्तोत्र जपे विनियोगः ध्यानम् ध्यायेदाजानुबाहं ध्रुतशरधनुषं बद्धपद्मासनस्थं पेतं वासोऽवसानं नवकमलधलस्पर्धिनेत्रं प्रसन्नम् वामाङ्कारूढसीतामुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुरुजटामण्डलं रामचन्द्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसां महापातकनाशनम् ज्ञात्वा नीलोत्पालश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामकुटमण्डितं सासितो न दनुर्भाणपाणिं नक्तं स्वलीलया जगत्रातो आविर्भूतमजं विभुम् राम रक्षात् पटेत् प्राजः शिरोमे राघवः पातु फालं दशरथात्मजः कौसल्ये यो दृशौ पातु विश्वामित्र कृति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधौ पातु भुजौ भग्ने च कार्मुकः करौ सीतापतिः पातु हृदयं जामदज्ञजित् मध्यं पातु करध्वंसि नाभिन् जाम्बवदाश्रयः सुग्रीवेश कटे पातु शक्तिनि हनुमत्प्रभुः उरोरघोत्तमः पातु रक्षः कुलविनाशकृत् जानुनि सेतु जङ्घे दशमुखान्तकः पादौ विभीषण पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षाम्य सुकृति पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पाताला भूतळ व्योमचारिणः छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभि रामेति रामभद्रेति राम रामचन्द्रेति वा स्मरन् नरोलप्यते पापैः भुक्तिं मुक्तिं च विन्दति जगज्जैत्रेकमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे धारये तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेतं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जय आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः

सौ ब्रह्मचारिणौ पुत्रौ दशरदस्मितौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानाम् श्रेष्ठा सर्वधनोष्मतः रक्षह कुलनिहन्तारौ त्रायेतां स्पृशा वक्षया सु गणिशङ्गसङ्गिरौ रक्षणाय मम राम लक्ष्मण वग्रतः पथि सदैव गच्छताम् सन्नद्धः कवची कड्की चापपानोधरो युव गच्छन्मो नरदोन्नश्च रामः पातु स लक्ष्मणः रामोदाचरदिशोरो लक्ष्मणानुचरोबी काकुत्सः पुरुषः पूर्णः कौसल्येयो रघोत्तमः वेदान्तवेद्यो यज्ञेशः च पुराणपुरुषोत्तमः जानकी वल्लभश्रीमान्न प्रमेय पराक्रमः इत्येतानि च नित्यं मत्भक्तः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वादलश्यामम् पद्माक्षं तवासनम् सुवन्ति नाम बिद्धैव ते संसारि नरः रामं लक्ष्मणपूर्वजं रघुवरम् सीतापतिम् रं काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं, धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं, शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथ करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वा श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेते मधुरं मधुराक्षरं आरोह्य कविताशाखं वन्दे पहट्तारं, दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं मा भर्जनं भवबीजानां भजनं सुखसम्पदां तज्जनं यमदूतानां राम रामेति गर्जनम् रामो राजमणिः सदा विजयते रामं रामेशं भजे रामेणाभिहता निसाचरचमो रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुत्तरं श्रीराम राम रामे रमे रामे, रामे मनोरमे सहस्रनाम रामनामवरानने रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम रामनामवरानने रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम रामनाम वरानने एते श्रीबुधकौशिकमुनि विरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम् जय श्रीराम